नमो भगवते वासुदेवाय। तृतीयस्कन्धः अध एकोनत्रिंशत्तमोऽध्यायः। देवहूतिरुवाच लक्षणं महदादीनां प्रकृते पुरुषस्य च स्वरूपं लक्ष्यते मीशां येन तत्पारमार्थिकं यथा साङ्ख्येषु कथितं यन्मूलं तत्प्रचक्षते भक्तियोगस्य मे मार्गं ब्रूहि विस्तरश्च प्रभो। विरागो येन पुरुषो भगवन् सर्वदो भवेत् आचक्ष्वजीवलोकस्य विविधा मम संसृतिः कालस्येश्वररूपस्य परेषां च परस्य ते स्वरूपं वद कुर्वन्ति यद्धेतो कुशलं जनाः लोकस्य मिथ्याभिमतेरचक्षुष चिरं प्रसुप्तस्य तमस्य नाश्रये श्रान्तस्य कर्मस्वनुविद्धया धिया त्वमाविराशी किल योगभास्करः। मैत्रेय उवाच इति मातुर्वचश्लक्षणं प्रतिनद्य महामुनिः आबभाषे कुरु श्रेष्ठ प्रीतस्तां करुणार्दितः। श्रीभगवानुवाच भक्तियोगो विगवितो मार्गैर्बाणिमिवाव्यते स्वभावगुणमार्गेण पुंसां भावो विभिद्यते अभिसन्धाय कुयो हिंसां दम्भं मात्सर्यमेव वा संरम्भी भिन्नदृग्भावं मयि कुर्यात् स तामसः विषयानभिसन्धाय यश ऐश्वर्यम् एव वा अर्चादावर्चयेद्यो मां पृथग्भावः स राजसः कर्मनिर्हारमुद्दिश्य परस्मिन् वा तदर्पणं यज्ञेद्यष्टव्यमिति वा पृथग्भावः स सात्विकः मद्गुणश्रुतिमात्रेण मयि सर्वगुहाशये मनोगतिरविच्छिन्न यथा गङ्गावसोऽम्बुधौ लक्षणं भक्तियोगस्य निर्गुणस्य ह्युदाहृतम् अहैतुक्यव्यभिहिता या भक्तिपुरुषोत्तमे सालोक्यसार्षि सामीप्यं सारूप्यैकत्वमप्युद दीनमानं न गृह्णन्ति विना मत्सेवनं जनाः स एव भक्तियोगाख्य आत्यन्तिक उदाहृतः येनादिव्रज्य त्रिगुणं मद्भावायोपपद्यते निषेविते नाम निमित्तेन स्वधर्मेण महीयसा क्रियायोगेन शस्तेन नातिहिंस्रेण नित्यशः मद्विष्णुदर्शनस्पर्श पूजास्तुद्यभिवन्दनैः भूतेषु मद्भावनया सत्त्वेन संगमेन च महदां बहुमानेन दीनानामनुकम्पया मैत्रा चैवात्मतुल्येषु यमेन नियमेन च आध्यात्मिकानुश्रवणानां सङ्कीर्तनत्ता च मे आर्जवेनार्यसङ्गेन निरहं क्रियया तथा मद्धर्मणो गुणैरेतैः परिसंशुद्ध आशयः पुरुषस्याञ्च साभ्येदि श्रुतमात्रगुणं हि मां यथा वातरथोघ्राणम् आवृन्ते गन्ध आशयात् एवं योगरथं चेद आत्मानमविकारि यत् अहं सर्वेषु भूतेषु भूतात्मावस्थितः सदा तमवज्ञाय मां मर्त्यः कुरुतेर्चा विडम्बनं यो मां सर्वेषु भूतेषु सन्दमात्मानमीश्वरं हित्वार्चां भजते मौढ्यात् भस्मन्येव जुहोति बुधः द्विषदः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनश्यान्ति मृच्छति अहमुच्चावच्छैद्रव्यैः क्रियन्योल्पन्नया नखे नैव तुष्येर्चिदो छायां भूतग्रामावमानिनः अर्चादावर्चयेतावा धीश्वरं मां स्वकर्म कृत यावन्न वेद स्वहृदि सर्वभूतेष्वस्थितम् आत्मनश्च परस्यापि यः कर्योत्यन्तरोदरं तस्य भिन्नदृशो मृत्यु विदधे भयमुल्बणम् अधमां सर्वभूतेषु भूतानात्मनं कृतालयम् अहयेदानमानाभ्यां मैत्र्या भिन्नेन चक्षुषा जीवा श्रेष्ठा ह्यजीवानां ततः प्राणभृतः शुभे ततः सच्चित्ता प्रवरास्त तच्चेन्द्रियवृत्तयः तत्राभिस्पर्शवेदिभ्यः प्रवरारसवेदिनः तेभ्यो गन्धविदः श्रेष्ठात् ततः शब्दविदो वराः रूपभेदे विदस्तत्र ततश्चोभयतो ददः
तेषां बहुपदा श्रेष्ठा चतुष्पादस्तदोद्विपात् तदो वर्णाश चत्वार तेषां ब्राह्मण उत्तमः ब्राह्मणेष्वभिवेदज्ञो हृद्यज्ञोऽभ्यधिसत्त्वदः अर्थज्ञात् संशयच्चेता तदश्रेयान् स्वकर्मकृत् मुक्तसङ्गस्तदो भूयान् अगोधा धर्ममात्मनः तस्मान्मयर्पिदाशेष क्रियार्थात्मा निरन्तरः मय्यर्पिदात्मनः पुंसो मयि सन्न्यस्तकर्मणः न पश्यामि परं भूतम् अकर्तुः समदर्शनात् मनः सहितानि भूतानि प्रणमेत् बहुमानयन् ईश्वरो जीवकलया प्रविष्टो भगवानिति भक्तयोगश्च योगश्च मया मानव्युदीरितः ययोरेकतरे नैव पुरुषः पुरुषं व्रजेत् एतद्भगवतो रूपं ब्रह्मणः परमात्मनः परं प्रधानं पुरुषं दैवं कर्म विचेष्टितं रूपभेदास्पदं दिव्यं काल इत्यभिधीयते भूतानां महदादीनां यतो भिन्नदृशां भयं यो न प्रविश्य भूतानि भूतैरत्यखिलाश्रयः स वैष्ण्याख्योऽधियज्ञोत्सौ कालः कलयतां प्रभुः न चास्य कश्चिदद्युतो न द्वेषो न च बान्धवः आविश्यत्य प्रेमत्तो असौ प्रमत्तं जनमन्दकृत् यद्भयाद्वादिवातो अयं सूर्यस्तपदि यद्भयात् यद्भयाद्वर्षदे देवो भगनो भाति यद्भयात् यद्वन्नस्पदयो भीदा लता चौषधिभिः सह स्वे स्वे काल अभिगृह्णन्ति पुष्पाणि च फलानि च स्रवन्ति सरिदो भीदा नोत्सर्पत्युद्धरिद्यतः अग्निरिद्धे स गिरिभिर्भूर्णं मज्जति यद्भयाद् नभो ददाति श्वसतां पदं यन्निवमाददः लोकं स्वदेहं तनुदे महान् सप्तभिरावृतं गुणाभिमानिनो देवा सर्गादिश्वस्य यद्भयात् वर्तन्ते अनुयुगं येषां वश एतच्चराचरं सो अनन्दो अन्धकरः कलो अनादिराकृतवयः जनन् जनेन जनयन् मारयन् मृत्युनान्तकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने एकोनत्रिंशतमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।